अथ श्री गरुडकवचम्। श्रीगुरुभ्यो नमः। हरिः ओम्। अस्य श्री गरुडकवच स्तोत्रमन्त्रस्य नारद महर्षिः वैनतेयो देवता अनुष्टुप्छन्दः मम गरुडप्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। शिरो मे गरुडः पातु ललाटं विनुता सुता, नेत्रे तु सर्पः पातु कर्णं पातु सुरार्चितः, नासिकां पातु सर्पारि वदनं विष्णुवाहनः, सूर्यसूतानुजं कण्ठं भुजौ पातु महाबलः, हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः, नखायुधः पातु कक्षौ मुक्तिफलप्रदः, स्तनौ मे विहगः पातु हृदयं पातु च सर्वदा, स्तनौ मे विहगः पातु हृदयः पातु सर्वदा, नाभिः पातु महातेजा कटिः पातु सुधाहरः, ऊरोः पातु महावीरः जानुने चण्डविक्रमः, जङ्घे दण्डायुधः पातु गुल्फौ विष्णुरथः सदा, सुवर्णः पातु मे पादौ तार्क्ष्यः पादाङ्गुली तथा, रोमकूपानि मे वीरः त्वचं पातु भयावहः, इत्येवं दिव्यकवचं पापघ्नं सर्वकामदः, यः पठेत् प्रातरुत्थाय विषदोषं प्रणाश्यति, त्रिस्सन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः, द्वादशां पठेद्यस्तु मुच्यते शत्रुबन्धनात्, एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः, वज्रपञ्जरनामेदं कवचं बन्धमोचनम्। इति श्री नारद गरुड संवादे गरुडकवचं सम्पूर्णम्। श्रीकृष्णार्पणमस्तु।